दासी त्वमेव केवलं हं दासि त्वमेव सर्वं खलिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवतो माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवदक्षिणातात् अवचोद्भारतात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं मङ्गलस्वं चिन्मया त्वमानन्दमय स्वं ब्रह्ममया त्वं सच्चिदानन्दासि धियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवतो माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमो शिष्यम् अवपश्चातातम् अवपुरस्तातम् अवदक्षिणातातम् अवचोद्भारतातम् अवाधरातातम् सर्वतो मां पाहि पाहि समन्तातम् त्वं मङ्गलस्वं चिन्मया त्वमानन्दमय स्वं ब्रह्ममया त्वं सच्चिदानन्दासि धियोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं ज्ञानमयो विज्ञानमयोऽसि त्वं साक्षादात्मासि नित्यं कृतं वच्मि सत्यं वच्मि अवतो माम् अववक्तारम् अवश्रोतारम् अवदातारम्